वैदिकयोगः, तान्त्रिकयोगः, कश्मीरशैवयोगः, पौराणिकयोगः इति विभिन्नस्वरूपेण अयमेव योगः दृश्यते। तत्र प्रसिद्धानां केषाञ्चन योगिनां विषये वयं द्रक्ष्यामः, परन्तु प्रत्येकमपि कालविशेषे योगः भिन्नस्वरूपेण भारते विकसितः। वयं वैदिकयोगं पश्यामः, तत्र केषुचन सूक्तेषु योगस्वरूपं न प्रतिपादितं चेदपि, यद्यपि तस्मिन् अर्थे योगशब्दः न प्रयुक्तश्चेदपि केषुचित् सूक्तेषु योगिनां वर्णनं कृतं। यथा केशिसूक्ते, यथा व्रात्य, तादृशसूक्तेषु यथा वर्णनम् उपलभ्यते तद्वारा अस्माभिः ऊहितुं शक्यते यत् तद्वर्णनं सर्वथापि योगिनां विषये सङ्गच्छते इति। अतः वैदिकयोगस्य विषये वयं पूर्णतया संहिता, ब्राह्मण, आरण्यक, उपनिषद् ग्रन्थान् आधृत्यैव योगस्य विवेचनं कर्तुं शक्नुमः। पुनश्च तद् भिन्नतया कश्चन तन्त्रयोगः विकसितः। अनन्तरं तन्त्रयोगे तावत् यथा कुलार्णवतन्त्रे, रुद्रयामल इत्यादि यामलतन्त्रे वा दामरतन्त्रे वा तादृशतन्त्रग्रन्थेष्वपि योगः विकसितः। पुनश्च तेषु ग्रन्थेषु, तन्त्रग्रन्थेषु यथा योगखण्डमित्येव एकं खण्डं भवति, यथा चर्याखण्डं, योगखण्डं, ज्ञानखण्डं, तर्हि योगखण्डमिति एकं खण्डं स्वीकृत्य तद्वारापि योगस्वरूपं बोधयितुम् इष्टवन्तः। अतः तान्त्रिकयोगस्वरूपमपि एकं पृथक् वर्तते। पुनश्च नवमशतकस्य वसुगुप्तमहोदयस्य शिवसूत्राणि आरभ्य तदनन्तरकाले यथा काश्मीरयोगः विकसितः, तत्र शिवसूत्राणि, शिवदृष्टिः, तन्त्रालोकः, स्पन्दकारिकाः, तदितरग्रन्थाश्च यथा प्रत्यभिज्ञाविवृतिविमर्शिनी, प्रत्यभिज्ञाहृदयम् इत्यादि ग्रन्थ, महार्थमञ्जरी इत्यादयः ग्रन्थाः तत्र अन्तर्भवन्ति। यतः तेषु बहुषु ग्रन्थेषु योगस्य स्वरूपं विवृतम्। अयं काश्मीरयोगः क्रमेण वयं द्रक्ष्यामः, केवलम् उद्देशमात्रेण अत्र बोध्यते। पौराणिकयोगः इति, यतः अभावयोगः, महायोगः इत्यादि बहवः योगप्रकाराः तेषु पुराणेषु प्रतिपादिताः, दर्शिताः। यथा शिवयोगः, अभावयोगः, महायोगः इति ते योगाः अस्माकं प्राचीन योगशास्त्रपरम्परायां मूलग्रन्थेषु न लभ्यन्ते। एते तावत् प्रकाराः पुराणेभ्यः सङ्ग्रहणीयाः, तथा तेपि सन्ति। एवं योगपरम्परा दृश्यते इति। पुनः अस्माकं पतञ्जलियोगपरम्परायां हिरण्यगर्भो योगस्य वक्ता नान्यः कदाचन इत्युक्तरीत्या हिरण्यगर्भस्य नाम श्रूयते। हिरण्यगर्भ इति अस्माकं परम्परायाम् अर्थात् वेदान्तपरम्परायां प्रथमो जीवः, समष्टि अज्ञानोपहित चैतन्यम् इति अन्यदेव। परन्तु भागवते हिरण्यगर्भस्य उल्लेखो दृश्यते, सः कश्चन योगाचार्यः इति। अतः सर्वदापि वेदान्तोक्त हिरण्यगर्भात् कश्चन अन्य एव अस्मादृशः पुरुषः आसीत्, स एव योगं प्रवर्तितवान् इत्यपि ऊहः भवितुम् अर्हति। ततः हिरण्यगर्भात् अनन्तरं पतञ्जलिमहर्षेः नाम श्रूयते। तदनन्तरम् इतरे आचार्याः समुद्भूताः, ते सर्वेपि आचार्याः योगस्य स्वरूपं सुष्ठुतया उपस्थापयितुं प्रयत्नं कृतवन्तः इति वयं जानीमः। एतस्यां परम्परायां यथा वयं योगस्य प्राचीनं स्वरूपं ज्ञातुं प्रयत्नं कुर्मः, तत्र इदं बोध्यते यत् दार्शनिकं न, तद् भिन्नमेव एकं स्वरूपं, तद् अस्माकं आधुनिकगणनानुसारं बिफोर् क्राइस्ट इति। तर्हि एक 500-600 वर्षेभ्यः प्राकेव विकसितमिति एके वदन्ति। परन्तु तत्र 300-400 वर्षेभ्यः प्राक् एतद् विकसितम् इत्यपि वक्तुं केचन आधाराः लभ्यन्ते। तत्र फर्स्ट आर्कियोलॉजिकल एविडेंस तद् इंडस वैली तादृश सभ्यतायाः स्टोन सील्स इति शिलामुद्राणि यानि उपलब्धानि, तत्रापि
योगस्वरूपं प्राप्तुं शक्यते। ऋग्वेदस्य केशसूक्तस्य गभीरम् अध्ययनं कृत्वा कार्ल वेर्नर् इति पाश्चात्यः कश्चन विद्वान् एवं ब्रवीति यत् प्राचीनयोगिनीनां च उल्लेखः ऋग्वेदस्य केशिसूक्ते लभ्यते इति एकम्। यतः केशि इति अस्माकं केशाद्वो अन्यतरस्यामिति सूत्रेण यथा केशवः इति भवति तथा केशि इत्यपि भवति। अतः ये जटाधारिणः केशधारिणः भवन्ति, ये तावत् मुक्तसञ्चाराः सर्वत्र परिभ्रमन्ति स्म, तेषां विषये तद्वर्णनम् इति केचन तद् योजयन्ति। तथा केशिसूक्ते व्रात्यसूक्तेऽपि यादृशं वर्णनमस्ति तद् योगस्यैव वर्णनं, योगिनां वर्णनम् इति कथयन्ति। परन्तु धर्मशास्त्रस्य समग्रम् इतिहासं ये रचितवन्तः ते पी.वी. काणे महोदयाः, तेषाम् अभिप्राये तावत् वेदेषु तत्र तत्र योगशब्दे प्रयुक्तेपि स योगशब्दः यस्मिन् अर्थे अधुना प्रयुज्यते तस्मिन् अर्थे न प्रयुक्तः पूर्वम् इति स्पष्टम् अभिदधाति। अतः पंचमे भागे, धर्मशास्त्रस्य पंचमे भागे वयम् एतद् मतं द्रष्टुं शक्नुमः। यथा युञ्जते मन उत युञ्जते इति मन्त्रे युञ्जते इति अयं शब्दः प्रयुक्तः, तथा तत्र मनः युञ्जते इति कारणेन कदाचित् पातञ्जल योगस्वरूपम् अभिहितं स्यात्। परन्तु तत् पूर्वकाले यत्र यत्र योगशब्दः प्रयुक्तः, युक्तशब्दः प्रयुक्तः, तत्र सर्वत्रापि चित्तवृत्तिनिरोधात्मक योग एव अभिप्रेतः इति वक्तुं न शक्यते। अतः किं वक्तव्यं? तत्र योजनं नाम यथा यूनियन इति वयं वदामः, कनेक्शन इति, तस्मिन्नेव अर्थे प्रयुक्तः। स च अर्थः पतञ्जलि महर्षेः नितराम् अनभिप्रेतः। पतञ्जलि महर्षिः तस्मिन् अर्थे न प्रयुङ्क्ते। अतः सर्वथापि भिन्नविधः योगः सः चित्तवृत्ति निरोधार्थे न प्रयुक्तः इति बहूनां मतम्। तथापि किञ्चित् गभीराध्ययने कृते दृश्यते यत् आङ्गिरस इति महर्षेः ओंकार ध्यानस्य मतमेकं दृश्यते वेदेषु, सैव प्रणवसाधना इति। तर्हि अंगिराः महर्षिः प्रणवसाधनां कृतवान्, बोधितवान्। अतः प्रणवोपासना इति अत्यन्त प्राचीनकालात् आगता इति एकः विषयः। पुनः अथर्व इति सोपि अस्माकं शरीरस्य उत्कृष्ट सर्वश्रेष्ठ स्थाने ध्यानं बोधितवान्। अतः ध्यानस्यापि उल्लेखः तत्र वर्तते वेदेषु इति। दध्यं महर्षेः मधुविद्या इति तस्याम् अस्माकं अन्तर्निहितस्य मधुविशेषस्य साक्षात्कारः, तदर्थं प्रयत्नः इति कश्चन विषयः। भृगु महर्षिः आध्यात्मिक वह्नेः आविष्कारं कृतवान् इति भृगुर्वै वारुणिः पितरम् उपससार इत्यादि सूक्तेन ज्ञायते, उपनिषत् प्रसंगेन। भृगुर्वै वारुणिः इति अस्माकं पंचकोशानां यद् विवरणं जातं तैत्तिरीय उपनिषदि, वस्तुतः तद्विवरणमपि अस्माकं योगाभ्यासमेव अभिव्यञ्जयति इति एकं मतं। तथा विश्वामित्रः अग्नि उपासनां कृतवान् इति, वह्न्युपासनां कृतवान् इति। तथा विश्वामित्रस्य तत्सूक्ते, भरद्वाजस्य आत्मपरिशुद्ध्यर्थं योगः इति तत्र, गृत्समद महर्षेः अग्निसूक्ते, दीर्घतमसः वाक्साधना सूक्ते, अत्र सर्वत्रापि योगस्यैव केचन बिन्दवः उपलभ्यन्ते। विस्तृतरूपेण विकसितरूपेण न लभ्यन्ते चेदपि बीजरूपेण तत्र तत्र ते लभ्यन्ते इति एकं मतम्। अतएव वयं यदा उपनिषत् तैत्तिरीय उपनिषदादिकं पठामः तदा अस्माकं चक्षुषोः पुरतः विलसति यत् यथा व्यपोह्य शीर्षकपाले, एतद् तैत्तिरीय उपनिषदि मन्त्रवाक्यं। तत्र तावत् यथा प्रणवस्य विषये उच्यते यत् ब्रह्मणः कोशोऽसि मेधया विहितः, आवहन्ति विचन्वाना कुर्वाणाचीरमात्मनः, तत्रैव व्यपोह्य शीर्षकपाले द्यौरिति प्रतितिष्ठति इत्यादि वाक्ये स्पष्टमेव अस्माकं कपाल भागात् बहिर्निस्सरन्ती काचन
शक्तिः वर्णिता इति। एतत् छिन्नमस्ता इति तन्त्रशास्त्रे, योगशास्त्रे तावत् अस्माकं कपालभागात् आकाशं प्रति प्रवहन्ति शक्तिः इति तद्वर्णनमपि लभ्यते। केवलं तद्दृष्ट्या अस्माभिः द्रष्टव्यमिति। तथा प्राचीन वेदकालात् उत्तरं वयं पश्यामः, ब्राह्मणग्रन्थेषु आरण्यकग्रन्थेष्वपि तत्र तत्र एतादृशप्रसङ्गाः उपलभ्यन्ते, यत्र केवलं सूचनमात्रेण योगः स्पृष्टः, परन्तु उपनिषत्सु तस्य विकसितरूपं लभ्यते। यथा एतेषाम् अस्माकम् ईशावास्य उपनिषदं न पश्यामः, यदि वयं केनोपनिषदं पश्यामः तत्र उमाख्यानं, तदनन्तरं कठोपनिषदि नचिकेतसः कथा, परन्तु तस्मिन् प्रसङ्गे योगशब्दस्य उल्लेखः कृतः, स्थिराम् इन्द्रियधारणामिति योगस्वरूपं कथितमपि। यद्यपि तद् सम्पूर्णतया विकसितं न, एकशास्त्ररूपेण विकसितं न, तथापि केचन अंशाः तत्र लभ्यन्ते। प्रश्न मुण्डक माण्डूक्य उपनिषत्सु मुण्डकोपनिषदि केचन बिन्दवः उपलभ्यन्ते योगस्य। तत्र माण्डूक्योपनिषदि ओङ्कारस्यैव उपासना वर्ण्यता इति कारणेन तत्र नोपलभ्यते, परन्तु गौडपादकारिकासु पुनः योगशब्दः स्वीकृतः। तत्र अस्पर्शयोगो नाम दुर्दर्शः योगिनोऽपि तस्मिन् बिभ्यति इति उल्लेखोऽपि अस्ति। अतः गौडपादकाले किञ्चित् योगः विकसितः इति कारणेन तस्य स्पष्ट उल्लेखः वर्तते, परन्तु मूलमन्त्रेषु कुत्रापि योगः नास्ति, केवलं चतुर्थम् अद्वैतमिति मन्यन्ते इति कृत्वा तत्र जाग्रत् स्वप्न सुषुप्ति तदुत्तर चतुर्थी अवस्था इत्येव बोधिता। तदनन्तरं वयं छान्दोग्योपनिषदि बृहदारण्यकोपनिषदि पश्यामः, प्रायशः वेदान्त एव अर्थात् ब्रह्मविषयकविचारे एव बोधितः, तथापि तत्र तत्र योगस्य स्पर्शः कृतः, परन्तु स्पष्टः उल्लेखः, विस्तृतः उल्लेखः श्वेताश्वतर उपनिषदि उपलभ्यते। अत एव शङ्कराचार्याः तावत् श्वेताश्वतर उपनिषदः अपि भाष्यं लिखन्तः तत्र योगस्य स्वरूपं स्पष्टं कथितवन्तः। विशिष्य नाडीशोधन अनन्तरं प्राणायामे अधिकारः इत्यादि विषयाः शङ्करभगवत्पादैः केवलम् श्वेताश्वतर उपनिषद् भाष्येव प्रतिपादिताः। अन्यत्र तादृश योगप्रसङ्गाः तैः तदा स्पष्टं नोक्ताः। एवं वयम् उपनिषत् कालपर्यन्तं पश्यामः। तदनन्तरं प्रायशः षष्ठे अर्थात् क्रिस्तोः पूर्वं षष्ठे शतके त्रिपिटकग्रन्थाः यदा सङ्कलिताः पालीभाषायां, तत्र मध्यमनिकाय इति मध्यमनिकायरूपेण प्रसिद्धः सः ग्रन्थः। तत्र अङ्गुत्तरनिकाय इत्यत्र ध्यायिन् इति ध्यायिनः वर्णिताः। अतः ध्यायिनां वर्णनं त्रिपिटकग्रन्थे वर्तते। तत्र तस्य सादृश्यं वयं मुनिभिः केशिभिः द्रष्टुं शक्नुमः, अर्थात् मुनिभिः वैदिककेशिभिः वयं द्रष्टुं शक्नुमः। तर्हि ध्यायिनां वर्णनं त्रिपिटकग्रन्थे कृतं। पुनश्च तत्रैव विशुद्धमग्गग्रन्थे विस्तृतरूपेण बहवः ध्यानप्रकाराः वर्णिताः। अर्थात् एतद् उपनिषत्काल समीपकाले बौद्ध दर्शनस्य विकासकाले एतत् सर्वमपि पुनश्च चर्चितं चर्वितं पुनश्च आमोदितं तदेव प्रकटितुं प्रयत्नः अपि कृतः। अतः प्राचीनकाले बौद्धदर्शनविकासकाले योगः कथं वा विकसितः इति जिज्ञासायां वयं योगबिन्दून् तत्र द्रष्टुं शक्नुमः त्रिपिटकग्रन्थेषु। तत्र विशिष्य भगवतो बुद्धस्य विविध ध्यानप्रकाराणां फलरूपेण याः योग अवस्थाः प्राप्ताः तासां वर्णनं यथा ललितविस्तरे इतरत्रापि उपलभ्यन्ते। तद् वर्णनम् अस्माभिः द्रष्टव्यं। यत्र विदिशानगरे एकदा बुद्धभगवान् रात्रेः चरम समये ध्यानमग्नाः बुद्धाः ध्यानमग्नाः एक ज्योतिष्मती प्रज्ञाम् उत्तीर्य उल्लङ्घ्य तदितर प्रज्ञाम् अधिगतवन्तः इत्यपि एकं वर्णनं दृश्यते। अतः केवलं ज्योतिष्मती इति शब्दोल्लेखः योगसूत्रे वर्तते,
परन्तु तदितरप्रवृत्तयः तत्र बौद्धदर्शने कथिताः। अतः भगवतो बुद्धस्य अनुभवविशेषाः अस्माभिः तत्र तत्र द्रष्टुं शक्यन्ते इति वयं वैदिककालात् बुद्धकालपर्यन्तम् आगताः। इदानीं केचन वदन्ति यत् अत्र सैबीरिया इत्यादि प्रदेशेषु शमनिजम् अपि आसीत्, अतः ततः एव योगः विकसितः इति केचन अभिप्रयन्ति। परन्तु तत् सर्वथा असमञ्जसम्, यतः अस्माकं योगे तावत् चित्तवृत्तिनिरोधात्मकमेव स्वरूपं दर्शितम्। तेषां शमनिजम् मध्ये केवलं रिचुवल्स् अर्थात् विविध क्रियाकलापः एव अधिकतया वर्णितः इति कारणेन तत् पूर्णतया योग इति वक्तुं न शक्यते इति अपरेषां मतम्। तदा वयं किञ्चित् अग्रे आगत्य कालं पश्यामः। तस्मिन् कालखण्डे यदा यवनाः अत्र आगताः तदा 4th शतके क्रिस्तोः पूर्वम् अलेक्साण्डर् यदा भारतदेशम् आगतः तस्य सहवर्तिषु जनेषु एकेन एवं रचितं योगिन्स् ऑफ इंडिया इति। ते उक्तवन्तः भारतदेशे तदा बहुत्र एतादृश जनाः दृश्यन्ते स्म ये जिम्नोसॉफिस्ट्स् इति नेकेड् फिलोसोफर्स् इति अघोरी अपि भवितुम् अर्हन्ति, नागसाधवः अपि भवितुम् अर्हन्ति, परन्तु तादृशाः योगिनः सर्वत्र दृश्यन्ते स्म इति एकम् उल्लेखं वयं पश्यामः। तत्र अलेक्साण्डर् तेन सहवर्तिना केनचित् मित्रेण एवं रचितमिति। अतः तेषामपि वर्णनं ग्रीक ग्रन्थेषु उपलब्धुं शक्यते। पुनश्च अग्रे वयं किञ्चित् अग्रे आगत्य गुप्तकालं पश्यामः। गुप्तकाले तावता कालेन तावत् हिन्दुइजम्, बुद्धिजम्, जैनिजम् इति हिन्दू बौद्ध जैन सम्प्रदायाः विकसिताः। तदा योगस्य एकं स्पष्टतरं स्वरूपम् आविर्भूतमिव वयम् अवलोकयामः। तस्मिन् काले कदाचित् 3. शतके योगा टेक्स्ट ऑफ पतंजलि इति। तर्हि पतंजलि महर्षिः अधुना यद् रूपम् उपलभ्यते योगसूत्राणां तस्मिन् रूपे सर्वमपि समाकलय्य अस्माकं पुरतः योगसूत्रग्रन्थरूपेण प्रस्तुतवान् इति एकं मतम्। अपरेषां मतानुसारं पतंजलि महर्षिः कतिपयसूत्राणि एव अरचयत्, इतरसूत्राणि केवलं प्रक्षिप्तानि इति। अतः फॉस्टर इत्यादि पाश्चात्य विदुषां मते तावत् बहूनि सूत्राणि केवलं प्रक्षिप्तानि। कतिपय वर्षेभ्यः प्राक् महाराष्ट्रेष्वपि केनचित् विदुषा कश्चन ग्रन्थः लिखितः। तत्र पतंजलि योगसूत्राणि केवलं 80 सूत्राणि, तत्र शताधिकसूत्राणि प्रक्षिप्तानि अनावश्यकानि इति एकं मतमपि लभ्यते। तद्विषये वयं चर्चां कुर्मः। तर्हि यादृशं योगसूत्र निर्माणं पतंजलि महर्षिणा कृतं, तत्र एकदा मनस्तत्वशास्त्रम्, एकदा आदिभौतिकशास्त्रम्, एकदा प्रमाणशास्त्रम्, एकदा थियोलॉजी इति सर्वमपि तत्र अस्माभिः द्रष्टुं शक्यते। यतः लघु लघूनि वाक्यानि भवन्ति, परन्तु तत् पृष्ठतः यावान् अर्थः अभिप्रेतः, यावान् अर्थो वा विवक्षितः, स च अर्थः अत्यन्तं गम्भीरतरो भवति। अतः स्थूलदृष्ट्या कस्मिंश्चित् अर्थे गृहीते अस्माभिः न सन्तोष्टव्यम्, यतः सः अर्थः स्थूलतया आपाततः प्रतीयते, न तु गंभीरतया। अतः अवश्यमेव अस्माभिः ततोपि गुरुतर अर्थान्वेषणे प्रयत्नरतैः भाव्यमिति अहं पश्यामि। तस्य उदाहरणानि अहम् अग्रे दास्यामि। एवं काचन परंपरा आरब्धा 3. शतकादिति खलु। तत्र पतंजलि महर्षेः नाम एतदर्थं सर्वप्रथमतया स्वीक्रियते यत् तत् पूर्वतनवर्तिनः योगविशेषस्य स्वरूपं ग्रन्थरूपेण नोपलभ्यते। यद्यपि त्रिपिटकग्रन्थेषु एतादृशं लभ्यते, तथापि पतंजलि महर्षेः प्राक् योगस्य एकं निश्चित स्वरूपं दत्वा ग्रन्थनिर्माणं केनापि कृतमिति न ज्ञायते। अतः पतंजलि महर्षेः कालादारभ्य योगविकासं वयं द्रष्टुं शक्नुमः। तत्र प्रत्येकमपि कालविशेषे 100 वर्षानन्तरं वा 200 वर्षानन्तरं वा कश्चन महानुभावः भुवम् अवतीर्णः। स च महानुभावः योगशास्त्रम् अधीत्य स्व अनुभवेन तद् सम्पोष्य
योगशास्त्रम् एकं एकेन विशिष्टेन रूपेण सह प्रस्तुतवान्। तेषु व्यासभाष्यमिति प्रसिद्धम्। व्यासभाष्यं विना पतञ्जलि महर्षेः योगसूत्राणां गम्भीरस्वरूपं ज्ञातुम् अस्माभिः न शक्यते एव इति तु निश्चप्रचम्। यतः पतञ्जलि महर्षेः सूत्राणि अल्पाक्षराणि परन्तु असन्दिग्धानि न सन्ति, क्वचित् सन्दिग्धानि, यथा ब्रह्मसूत्रेषु यथा वा इतरत्र। अतः भाष्यं विना तेषां सूत्राणां वयं गम्भीरम् अर्थम् आकलयितुं शक्नुमः इति तु न भवति। अतः सर्वथा भाष्याश्रयिणः वयम् अध्येतारः। अतः व्यासभाष्यमिति एकम् आविर्भूतम्। सर्वदापि तद् पठितॄणाम् अथवा पिपठिषूणां काचन जिज्ञासा वर्तते यत् व्यासभाष्य इति नाम्ना अयमेव बादरायणव्यासो वा? यदि व्यासमहर्षिः तर्हि कथं वा ब्रह्मसूत्रेषु द्वितीयाध्यायस्य द्वितीयपादे एतेन योगः प्रत्युक्तः इति योग प्रत्युक्ति अधिकरणे योगशास्त्रं किमर्थं वा सः निराकृतवान् इति काचन जिज्ञासा भवति, शंका भवति। तेन कारणेन केचन मन्यन्ते यत् उभावपि एतौ भिन्नौ इति। अस्तु, व्यासशब्दस्य सर्वथा व्यक्तिविशेषस्य नाम इत्येव न, व्यास इति समासशब्दस्य विभिन्नार्थे, समास इति शब्दः, व्यास इति तद् भिन्नार्थे। अतः व्यासः इत्युक्ते विपुलतया विवृतम् इत्येव। अतः व्यासभाष्यम् इत्युक्ते विपुलतया योगविषयाः यत्र चर्चिताः प्रतिपादिताः सः ग्रन्थः व्यासभाष्यमित्यपि वक्तुं शक्यते, तथा प्राचीनाः कथयन्ति च। व्यासभाष्यम् यत्र खलु व्यासभाष्ये चित्तस्वरूपं यद् योगसूत्रेषु न लभ्यते, चित्तस्वरूपं, चित्तधर्माः, कारणप्रकाराः, प्रधानस्वरूपं, प्रधानस्य प्रधानत्वं, तथा कैवल्यस्वरूपं, ज्ञानस्य अर्थात् दर्शनरूपस्य ज्ञानस्य मोक्षे का भूमिका, ज्ञानान् मोक्षः इति केवलम् औपचारिकम् इत्यादि बहवो विषयाश्चर्चिताः व्यासभाष्ये। तदनन्तरकाले अष्टमे शतके वाचस्पतिमिश्राणां कालः। अष्टमे शतके अथवा नवमे शतके वाचस्पतिमिश्राः यथा आगताः, ते योगतत्त्ववैशारदीं रचयित्वा प्राचीन पंडितानां परिपाटीम् अनुसरन्तः यथा योगशास्त्रं सम्यक्तया प्राचीकटन् अस्माकं पुरतः, तत् सर्वातिशायि वर्तते। यतः वाचस्पतिमिश्राणां व्याख्यानतः व्यासभाष्येऽपि अकथिताः केचन विषयाः अवगन्तुं शक्यन्ते। अतः वाचस्पतिमिश्राणां व्याख्यानं वयं सर्वदा अवलम्बामहे। परन्तु वाचस्पतिमिश्राणां व्याख्यानं अरुचिकरं पश्यन्तः विज्ञानभिक्षवः तदुत्तरकाले पुनः योगवार्तिकं रचितवन्तः, सः भिन्नविषयः। परन्तु तावत्पर्यन्तं वाचस्पतिमिश्राः अस्माकं प्रमाणम्। पुनश्च एकादश शतके भोजमहाराजाः आविर्भूताः। एकादश शतके ते तावत् मालव राजाः आसन्। ते भोजमहाराजाः तादृशराजकार्येषु बहुषु सत्स्वपि शास्त्ररक्षणे निमग्नाः बहुविधशास्त्रनिर्माणं कृतवन्तः। यथा समराङ्गणसूत्रधार, सरस्वती कण्ठाभरणादि विभिन्नान् ग्रन्थान्, वास्तुशास्त्रं, साहित्यशास्त्रं, व्याकरणशास्त्रं, यतः सरस्वती कण्ठाभरणे व्याकरणमपि विद्यते, तादृशग्रन्थान् ते रचितवन्तः। तथा महाराजानां राजमार्ताण्ड इति व्याख्यानमेकं वर्तते। सर्वथापि अत्यन्तं मौलिकं चिन्तनं तत्र अस्माभिः द्रष्टुं शक्यम्। यतः वाचस्पतिमिश्राणामेव सरणिम् अनुसरद्भिः भोजमहाराजैः एतादृशं व्याख्यानं रचितं यत् तत्र ये बिन्दवः इतरत्र नोपलभ्यन्ते, यद्विना अस्माकं योगशास्त्र अध्ययनं समग्रं न भवति, तादृशान् बिन्दून् ते प्रकटितवन्तः। तदनन्तरकाले विज्ञानभिक्षूणां कालः। विज्ञानभिक्षवस्तावत् एकया दृष्ट्या सर्वतन्त्रस्वतन्त्राः, शक्तिभाष्यं रचितवन्तः, योगसारसंग्रहं रचितवन्तः। ते विज्ञानभिक्षवोऽपि बहुशास्त्रकोविदाः इति कारणेन ते योगवार्तिकं रचयित्वा प्रायः वाचस्पतिमिश्राणामेव खण्डनं कृत्वा
तत्र केवलं वेदांत वासना वर्तते योगशास्त्र व्याख्याने, सा तु निराकर्तव्या। अतः मया नवीनः प्रयत्नः क्रियते इति विज्ञानभिक्षवः व्याख्यान सन्दर्भे उक्तवन्तः। अतएव यत्तु आधुनिक वेदांति ब्रुवा आहुः तन्न सम्यक् इति बहुधा वाचस्पतिमिश्राणामेव खण्डनं कृतवन्तः विज्ञानभिक्षवः। एतदनन्तरं सप्तदश शतके नारायणतीर्थाः आविर्भूताः। नारायणतीर्थाः काश्याम् आसन्। अधिकाशीं विराजमानाः एते नारायणतीर्थाः सर्वशास्त्रेषु प्रामाणिकग्रन्थान् रचितवन्तः। एतेषामेव खलु शिष्याः गौडब्रह्मानन्दाः इति। गौडब्रह्मानन्दीय व्याख्यापि अत्यन्तं प्रसिद्धा। एते नारायणतीर्थाः योगशास्त्रे व्याख्यानत्रयं रचितवन्तः। प्रायः एते एक एव, यत् एतादृश एकस्य शास्त्रस्य ग्रन्थेषु व्याख्यानत्रयं, यथा योगसिद्धान्तचन्द्रिका, योगचन्द्रिका, गूढार्थद्योतिका, योगदीपिका इति लघुव्याख्या बृहद्व्याख्या इति रूपेण व्याख्यानानि रचितवन्तः। एते नारायणतीर्थाः तथा न्यायचन्द्रिका, योगसिद्धान्तचन्द्रिका, सांख्यचन्द्रिका, वेदार्थद्योतनी इति अपि एका व्याख्या श्रूयते ब्रह्मसूत्रेषु, परन्तु मया नोपलब्धा सा व्याख्या। परन्तु नारायणतीर्थापि अत्यन्तं मौलिकचिन्तनं दर्शयन्ति। यथा योगलक्षणम् आरभ्य योगप्रकारेषु प्रायः एतेषु बहुषु विद्वत्सु योगतल्लजेषु केवलं नारायणतीर्थाः तादृशाः ये सम्यक् बहुविध योगप्रकारान् दर्शयित्वा स्वव्याख्यानं पुष्टतरं कृतवन्तः। अतः तत्र वयं वासनायोगं, चर्यायोगं, वयं ध्यानयोगं, हठयोगं, महायोगं, शिवयोगं, अभावयोगम् इति सर्वविध योगप्रकारान् द्रष्टुं शक्नुमः। तेन सह प्रथमं तावत् राजयोगे हठयोगस्य विषयान् आनीतवन्तः नारायणतीर्थाः। अतः हठयोगप्रकाराः कथं वा अत्र राजयोगे पतञ्जलियोगसूत्रेषु द्रष्टुं शक्यन्ते इति महान् कश्चन प्रयत्नो विहितः। तत्र तावत् ये केचन पतञ्जलियोगसूत्राणि अध्येतुम् इच्छन्ति तेषाम् अत्यन्तम् उपकारी इदं व्याख्यानं योगचन्द्रिका, योगसिद्धान्तचन्द्रिकादि। क्वचित् तस्मिन्नेव वा तदनन्तरकाले सदाशिवेन्द्रसरस्वत्यः आगताः। सदाशिवेन्द्रसरस्वत्यः तमिळप्रदेशे आसन्। ते अवधूताः, ते तावत् जीवन्मुक्ताः, आजीवनं काष्ठमौनं धृतवन्तः। तादृश सदाशिवेन्द्रसरस्वत्यः योगसुधाकरं रचितवन्तः। न केवलं योगसुधाकरं, ते तावत् ब्रह्मसूत्राणां ब्रह्मतत्त्वप्रकाशिनी इति व्याख्यानमपि रचितवन्तः। तेषां वैशिष्ट्यमिदं वर्तते यत् यत्र क्वचित् अस्माकं संशयो भवेत् तादृशस्थले एव व्याख्यानं कुर्वन्ति विशिष्य। अतः सदाशिवेन्द्रसरस्वतीनां योगसुधाकर व्याख्यानमपि सर्वदा उपादेयं भवति। आधुनिककाले हरिहरानन्द आरण्यकाः इति ये योगिनः आसन्, ते 12 वर्षाणि तपश्चरित्वा एकत्र एकान्तप्रदेशे केवलं सांख्यं योगञ्च अधीयानाः बहून् ग्रन्थान् ते प्रकटितवन्तः। तादृशाः हरिहरानन्द आरण्यक इति तेषां व्याख्या भास्वती इति काचित् उपलभ्यते। भास्वती व्याख्यायाः आधारेण वयं योगसूत्राणां इतोपि विपुलतरं स्वरूपं द्रष्टुं शक्नुमः। तथा अत्यन्तं शास्त्रीयं न्यायप्रणाल्या लिखितम् एकं स्वामिनारायण भाष्यम् उपलभ्यते। वल्लभ आचार्यैः काश्यां रचितमिदं व्याख्यानं स्वामिनारायण व्याख्यानं। यद्यपि स्वामिनारायण वेदान्तगत विषयाः योगशास्त्र व्याख्याने न दर्शिताः, तथापि यत्र यत्र योगशास्त्र विषयाः स्पष्टतया प्रतिपादनीयाः तत्र नव्यन्यायशास्त्र भाषया ते प्रतिपादिताः। यतः एते व्याख्यातारः आचार्याः वल्लभदेवाः ते कारिकावली मुक्तावली व्याख्यानमपि कृतवन्तः अत्यन्त प्रौढभाषया। अतः सा वासना कदाचित् भवेत्, तया वासनया अत्रापि व्याख्यानं कृतवन्तः स्युः इति मम प्रतिभाति। इतोपि शंकराचार्य नाम्ना किञ्चित् व्याख्यानम् उपलब्धम्। टी.एस्. रुक्मिणी महोदय बहोः कालात् प्राक् सम्पादितं प्रकाशितं च।
विवरणम् इति एकं व्याख्यानं। तत्र आद्यशङ्कराचार्याणामेव इदं व्याख्यानं भवेत् किम् इति बहूनां शङ्का। एकधा सम्यक् अधीते तस्मिन् व्याख्याने एतदस्माकं बुद्धिगोचरं भवति यत् शङ्कराचार्याणां शैली तत्र न दृश्यते। यतः शङ्कराचार्याः विभिन्नया शैल्या तर्कम् उपस्थापयन्ति, न तु सर्वत्र अवयवत्रयं वा अवयवपञ्चकं वा न उपयुज्यते। तादृशी शङ्कराचार्याणां शैली। परन्तु तत्र मया आश्चर्यम् अनुभूतं यत् विवरणनामके योगव्याख्याने शङ्कराचार्य विरचिते बहुत्र अवयवप्रणाल्या तर्कविषयाः प्रस्तुताः। अतः यः कश्चन विषयः स्यात् योगस्य, सः विषयः तर्कप्रणाल्या एवं प्रस्तुतः। पुरुषोऽस्ति भोक्तृभावात् इति भवति चेत् तावता एक न्यायप्रयोग एव दर्शितः तैः इति तेन कारणेन कदाचित् अपरे नाङ्गीकुर्वन्ति यद् एतत् आद्यशङ्कराचार्याणां कृतिरिति। पुनः अस्माकं मध्यकाले तन्त्रयुगे विशिष्य नाथसम्प्रदायस्य महत्त्वं दृश्यते। तन्त्रयुगे तन्त्राणि विकसितानि इति पूर्वमेव कथितं। तन्त्राणि तावत् प्राचीनानि, ते कथयन्ति वस्तुतः वेदेभ्यः अपि प्राचीनानि तन्त्राणि इति ते कथयन्ति। अतः आगम निगम रूपेण तन्त्रविकासः दर्श्यते। आगम निगम इति, आगम इति पार्वती पृच्छति शिवः कथयति, निगम इति शिवः पृच्छति पार्वती कथयति इति वयं स्थूलतया अवगच्छामः। परन्तु आगम निगम ग्रन्थाः यदा विकसिताः, कुलार्णवतन्त्रं तथा कौलतन्त्रं वा यामलतन्त्राणि वा, यथा रुद्रयामल विष्णुयामल स्कन्दयामल इत्यादि यामलतन्त्राणि, तर्हि तस्मिन् काले एकं योगस्वरूपं वयं पश्यामः। तदनन्तरकाले वस्तुतः योगस्य अर्थात् तान्त्रिकयोगस्य विकासः आदिनाथ परम्परायां मत्स्येन्द्रनाथ जालन्धरनाथ उपदेशद्वारा समुपलभ्यते। अतः तान्त्रिकयोगः इति द्रष्टव्यं चेत् मत्स्येन्द्रनाथ जालन्धरनाथयोः उपदेशेषु एव द्रष्टव्यम्। मत्स्येन्द्रनाथस्य समकालीनः शिष्यश्च गोरखनाथः आसीत्। तथा नवनाथेषु रावणनाथः, चर्पटनाथः, मीननाथः, चौरङ्गीनाथः, तथा गोपीचन्द्रः इति जालन्धरनाथस्य शिष्यः, तथा गहनीनाथः इति आसन्। तत्र केचन महाराष्ट्रम् आगताः। एते गोरखनाथाः तत्र श्रीलङ्का पर्यन्तम्, अफगानिस्तान् पर्यन्तं, पाकिस्तान् लाहौर् पर्यन्तं, तथा टिबेट् पर्यन्तं गताः, सर्वदा परिभ्रमन्तः परिव्राजकाः आसन्। अत एव यत्र कुत्रापि तैः गतं तत्र सर्वत्रापि तेषां मुद्रा वर्तते, तेषां कश्चन गभीरः प्रभावो दृश्यते। तादृशाः गोरखनाथ महोदयाः। ते यदा महाराष्ट्रम् आगताः तदा तेषां कश्चन गहनीनाथः इति शिष्यो जातः। गहनीनाथः चर्पटनाथः उभावपि अत्रैव आस्ताम्। पुनः चौरङ्गीनाथः इति तत्र कनकपर्वतसमीपे मिलितः इति श्रूयते काचन कथा। गोरखनाथद्वारा नाथसम्प्रदाये दीक्षां प्राप्य गहनीनाथः यदा नाशिक् प्रान्तम् आगतः, नाशिक्, तदा एका विचित्रा घटना घटिता। यत् तत्र पर्वत उपत्यकासु यदा विचरन्तः आसन् नाथाः, तदा एकः व्याघ्रः आगतः। तस्मिन्नेव समये तत्र निवृत्तिनाथस्य पितरौ ज्ञाननाथः, सोपाननाथः इति सर्वे सपरिवारं दर्शनार्थं गतवन्तः। परन्तु अकस्मादेव व्याघ्रं दृष्ट्वा भीताः इतस्ततः पलायमानाः आसन्। तदा किमभवत् नाम एषः निवृत्तिनाथः साक्षात् गत्वा गहनीनाथम् आश्रितवान्। तदा गहनीनाथः तं गुहान्तर्भागं नीत्वा तस्मै नाथसम्प्रदायस्य दीक्षां दत्तवान् इति कथा श्रूयते। एषा कथा अत्यन्तं माहात्म्यम् एतदर्थं भजति यत् निवृत्तिनाथद्वारा नाथदीक्षां प्राप्तवान् ज्ञानदेवः नाथसम्प्रदायीयः। अत एव नाथपन्थीचा ज्ञानदीपु की हे योगाचल अकम्पु इति तद्विषये श्रूयते, यतः नाथसम्प्रदायीयः इति।
एतस्य भिन्नस्वरूपं सः गहनीनाथतः प्राप्तवान्। परन्तु गहनीनाथस्य योगाभ्यासः तदनन्तरं कथं वा विकसितः इति द्रष्टुं ज्ञानदेवानां ग्रन्था एव अस्माकं शरणं। यदि वयं ज्ञानदेवस्य अर्थात् ज्ञानेश्वर महाराजानां ग्रन्थान् न अधीमहे तर्हि अस्माकं नाथसम्प्रदायस्य योगपरम्परा गहनीनाथतः कथम् आगता इति द्रष्टुं न शक्यते। परन्तु भाग्यवशात् गोरखनाथानां बहवः योगग्रन्थाः लभ्यन्ते, यथा सिद्धसिद्धान्तपद्धति, गोरक्षशतकं, है ना, गोरखवाणी इत्यादयः ग्रन्थाः सन्ति। प्रायशः वेदान्त सम्मिश्रित योगविचाराः तत्र लभ्यन्ते इति। एवं नाथपरम्परायां ज्ञाननाथ अर्थात् ज्ञानदेव पर्यन्तम् एषा परम्परा आगता। विशिष्य नाथयोगस्य वयं स्पष्टं स्वरूपं पश्यामश्चेत् तत्र हठयोगेन सह सम्मिश्र्य वेदान्तं ते प्रतिष्ठापितवन्तः। एकदा अस्माकं पृथिव्यां नाथयोगान् त्यक्त्वा योगिन एव न सन्ति इति भावना आसीत्। अर्थात् योगी इति चेत् नाथयोगी इत्येव तादृशी प्रथा भवति स्म। यतः तादृशः महान् कश्चन प्रभावः तैः दर्शितः। तादृशाः योगिराजाः आसन्, गोरखनाथ, मत्स्येन्द्रनाथ इति। अनन्तरं तेषां विषये बह्व्यः कथाः इतस्ततः प्रसृताः। तादृश महानुभावाः इमे पुनः 12 शतके, यतः 11 शतके गोरखनाथ इति वयं जानीमः, तदनन्तरकाले 100 वर्षानन्तरकाले कदाचित् एवं ज्ञानेश्वर महाराजाः तेपि आसन्। परन्तु केवलं वयसः 15तमे वर्षे तैः भगवद्गीता व्याख्या रचिता ज्ञानेश्वरी इति। 700 श्लोकानां भगवद्गीताम् अधिकृत्य 9,000 श्लोकानां व्याख्या रचिता, केवलं तादृशे अत्यन्तं सुकुमारे वयसि। परन्तु अचिरादेव ते समाधिं स्वीकृतवन्तः ज्ञानेश्वर महाराजाः 22तमे वर्षे। अतः ते तावत् सिद्धपुरुषा इति इदानीमपि मन्यते। पुनश्च तीर्थंकराणां काचन परंपरा आसीत्, यथा वैदिक परंपरा, यथा पतंजलि महर्षिणां सा परंपरा, यथा अस्माकं तंत्र परंपरा, तथा जैन परंपरा। जैन परंपरायां वस्तुतः सर्वेपि तीर्थंकराः योगिनः, यतः सर्वेपि ध्यानम् आचरन्ति स्म। परन्तु विशिष्य अचरङ्गसूत्र 500 शतके तथा महावीराणां विषयेपि सम्यक् बुध्यते। पुनः 4th शतके आचार्य भद्रबाहु इति सः स्वयं 12 वर्षाणि ध्यानं कृतवान् इति। यथा भगवतो बुद्धस्य विषये श्रूयते 7 वर्षाणि यावत् ध्यानम् आचरितवान् इति, अन्येषां विषयेपि श्रूयते यत् बहूनि वर्षाणि ते तथा ध्यानमग्ना एव तादृशान् योगानुभवान् प्राप्तवन्तः इति। अतः अत्र आचार्य भद्रबाहुषे पुनः अपरमपि नाम अस्माभिः स्वीकर्तव्यं कुन्दकुन्दाचार्य इति। यदि कुन्दकुन्दाचार्याणां नाम न स्वीकुर्मः तर्हि कदाचित् योगस्वरूपं सम्यक् न प्रतिपादितं स्यादित्यपि भयम्। ते पिण्डस्थध्यानं, पदस्थध्यानं, रूपस्थध्यानं, रूपातीतध्यानं, सवीर्यध्यानम् इत्यादि ध्यानप्रकारान् दर्शितवन्तः जैनाः। भवन्तः जानन्ति तत्र इदानीं प्रेक्षाध्यानमिति बहुधा प्रसिद्धमेव। पुनः योगोपनिषदः मध्यकाले विकसिताः। योगोपनिषदः प्राचीनाः न सन्ति, केवलं 13 शतकानन्तरमेव विकसिता इति बहुधा श्रूयते। योगोपनिषदः 20 इति अडयार् लैब्ररी ग्रन्थद्वारा ज्ञायते, परन्तु तत् केवलं विषयानुसारं तथा मंगलश्लोकानुसारं, मंगलमन्त्रानुसारं तैः कृतं विभजनमिति भाति। अन्यथा बह्व्यः उपनिषदाः तत्र वेदान्तसम्बद्धाः अपि, केचन विषयाः योगसम्बद्धाः सन्ति। अतः योगोपनिषदः यदि वयं पश्यामः तत्र बहवो विषयाश्चर्चिताः, तेषु अधिकारी कः इति योगसूत्रेषु न लभ्यते, योगव्याख्यानेष्वपि न लभ्यते। परन्तु विशिष्य अयमेव योगाधिकारी, एतादृशेन पुरुषेण भाव्यं, तदैव योगानुभवः प्राप्तुम् अर्हति इति विषयः। टाइप्स ऑफ योगा इति, योग प्रकाराः कति इति विषयः अन्यत्र नोपलभ्यते, योगोपनिषत्सु लभ्यते। तथा योग अंगानि, योगांगानि 8 इति पतंजलि महर्षेः मतं,
परन्तु योगोपनिषत्सु चत्वारि अङ्गानि, षडङ्गानि, षडङ्गो योग उच्यते इति षडङ्गानि, क्वचित् द्वादशाङ्गानि 15 अङ्गपर्यन्तं, यत्र देश काल मौन इत्यादि आहार इत्यादि अङ्गानि अपि स्वीकृतानि। तथा प्राणायाम विषयः, ओंकारोपासना, मुद्राबन्ध विषयः, नाडी षट्चक्र निरूपणम्, एतद् राजयोगे न लभ्यते। अतः योगोपनिषदः इति राजयोगस्य हठयोगस्य च सम्मिश्रणं स्वरूपमिति बोद्धुं शक्यम्। कुण्डलिनी जागरणं, नादानुसन्धानं, योग विघ्नाः, मनोलयः, उन्मनी अवस्था, सिद्धिलक्षणानि, समाधेः फलं, यौगिक आहारः, अनन्तरं कैवल्यम् इति एते विषयाः योगोपनिषत्सु लब्धुं शक्यते। मम केनचन छात्रेण मराठी भाषया योगोपनिषदाम् अध्ययनं कृतं, प्रस्तुतं च। पुनः एंड्रू फोर्ट इति सः किं पश्यति, विज्ञानभिक्षु व्याख्याने तावत् योगाद्वैतम् उपलभ्यते इति मतम्। यतः योगमपि स्वीकृत्य सांख्ययोगयोः सम्मिश्रणं तेन कृतम् इति किञ्चन मतमपि दर्श्यते। एवं प्रचलिते संप्रदाये महान् कश्चन प्रसिद्धः ग्रन्थः हठप्रदीपिका इति, केचन हठयोगप्रदीपिका इत्यपि कथयन्ति। स्वात्मारामयोगीन्द्रेण 15 शतके रचितः इति। अस्मिन् ग्रन्थे प्राचीन नाथपरम्परापि दर्शिता। आदिनाथतः के योग गुरवः आसन् इति काचन परम्परा दर्शिता। तदुत्तरं 4 परिच्छेदेषु योगविषयाः क्रमशः दर्शिताः, अत्यन्तं सुन्दरं सुलभं च। परन्तु अधुना लोणावला पुणेतः प्रकाशिते हठयोगप्रदीपिका ग्रन्थे वयं 10 परिच्छेदान् पश्यामः। तेपि कथयन्ति अयमेव प्राचीनतरः प्रामाणिकः योगप्रदीपिका ग्रन्थः इति। इदानीं तद्विषये संशोधनं कर्तव्यम्। तदनन्तरकाले कदाचित् 17 शतके घेरण्डसंहिता रचिता। तत्र घेरण्डः चण्डकपाली इति कामपि बोधयति योगं, सः प्रसङ्गः अत्र वर्णितः। परन्तु अत्र विशिष्य सप्तविधः योगः, शुद्ध्यर्थं 6 कर्माणि, आसनानि, मुद्रा, प्राणायाम, प्रत्याहार, ध्यान, समाधि इति विषयाः चर्चिताः घेरण्डसंहितायां। परन्तु एकया दृष्ट्या घेरण्डसंहिता इति संकलनं, परन्तु तस्मिन्नेव काले बहवः तादृशाः ग्रन्थाः रचिताः। तेषु ग्रन्थेषु एतादृशं सम्मिश्रणं दृश्यते। कदाचित् प्राचीन व्याख्यानप्रभावेण स्यात् स्वतन्त्रग्रन्थलेखनं जातं। यथा हठतत्त्वकौमुदी इति सुन्दरदेवस्य हठतत्त्वकौमुदी इति महान् ग्रन्थः, स्वरूपे एव महान् ग्रन्थः। तत्र मरणासन्नस्य पुरुषस्य लक्षणानि कानि इत्यपि दर्श्यते। यथा पतञ्जलि योगसूत्रेषु वयं अग्रे पश्यामः एकस्मिन् सूत्रे यत् मरणासन्नस्य पुरुषस्य लक्षणानि कानिचन अपरान्त लक्षणानि अरिष्टेभ्यो वा इत्यपि उक्तं तत्। तर्हि अपरान्त ज्ञानम् अरिष्टेभ्यो वा इति यत् अपरान्त ज्ञानं कथितं तद् एकत्र शिवसंहितायाम्, अनन्तरम् अत्र हठतत्त्वकौमुदी इति ग्रन्थे तत् सर्वमपि ज्ञातुं शक्यते। पुनः हठतारावली, हठरत्नावली इति हठयोगग्रन्थाः रचिताः। चेन्नैतः बालसुब्रह्मण्यं महोदयैः बिब्लियोग्रफी आफ् योगा मैन्युस्क्रिप्ट्स् इति ग्रन्थः रचितः। तत्रापि प्रकाशितानाम् अप्रकाशितानाम् अनेकेषां योगग्रन्थानां किञ्चन विवरणम् उपलभ्यते। तद्वारापि वयम् अग्रे संशोधनं कर्तुं शक्नुमः। इति घेरण्डसंहिता इति हठपरम्परा। योगी याज्ञवल्क्यमिति एकः ग्रन्थः। तत्र योगी याज्ञवल्क्यमहर्षेः गार्गी इति विदुष्याः द्वयोरपि संवादः तत्र दर्शितः। डेविड वाइट इति कैलिफोर्निया प्रोफेसर कथयति, कदाचित् एतद् 12 शतके वा 9 शतकात् अनन्तरं 12 शतकात् पूर्वं केनचित् दाक्षिणात्येन याज्ञवल्क्य नामकेन विदुषा
रचितः अयं ग्रन्थः इत्येव। परन्तु सम्यक् हठयोगस्य वेदान्तस्य च सम्मिश्रणं कृत्वा अयं ग्रन्थः सुष्ठु सरलया भाषया प्रतिपादितः इति। एवमपि योगी याज्ञवल्क्यम् इतोपि सनत्सुजातीय ग्रन्थेपि केचन विषयाः उपलभ्यन्ते। भगवद्गीतासु वयं जानीमः, भगवद्गीतासु योगशास्त्रे इति, अतः तत्रापि योगविषयान् वयं जानीमः। एतत् पृथक् स्वीकृत्य अस्माभिः काश्मीरशैवयोगं यदि वयं काश्मीरशैवयोगं पश्यामः, तत्र तन्त्रालोके, स्पन्दकारिकासु, शिवसूत्रेषु, प्रत्यभिज्ञाविवृति विमर्शिनी ग्रन्थे, अन्यत्र च यथा शिवदृष्टौ अन्यत्र च अनेके योगविषयाः उपलभ्यन्ते। तथा तत्त्वानां चितियोजनात् योगः स्यात् इति स्वयं अभिनवगुप्ताः कथयन्ति। तर्हि अभिनवगुप्तमतानुसारं योगः कः इत्युक्ते भिन्नमेव लक्षणं दत्तं। तथा योगो नान्यः, क्रिया नान्या, तत्त्वारूढा हि सा इति एकत्र वाक्यम् उपलभ्यते। तावदेव न, अस्माकं अभिनवगुप्ता पादैः योगिलक्षणान्यपि कथितानि। एते प्रमातारः इति तन्त्रालोके दशमे आन्विके एवं वर्ण्यते, यत्र सकल इति स्तरतः आरभ्य शिवप्रमाता पर्यन्तं योगिनः भवन्ति इति। यथा योगशास्त्रेपि सप्त तस्य सप्तधा प्रान्तभूमिः प्रज्ञा इति सूत्रे यथा प्रान्तभूमिः कथिता, तथा अत्रापि सकलतः सकल प्रलयाकल एवमेवं कृत्वा शिवप्रमाता पर्यन्तम् एवं वर्णनं कृतम् उपलभ्यते। तथा तेषां अर्थात् अभिनवगुप्तपादानां स्पष्टम् एकं मतं यत् सम्प्राप्तयोगी इति कश्चन भवति, केवलं योगस्य विषये जानाति वक्तुं शक्नोति, परन्तु योगानुभवं न प्राप्तवान्, सः सम्प्राप्तयोगी इति। पुनः कश्चन अभ्यासम् अनुष्ठानमपि करोति, तदनन्तरम् अग्रे गत्वा यदा सुसिद्धो भवति, सिद्धोपि न सुसिद्धो भवति, सः शिवसमानो भवति इत्यपि तत्र तन्त्रालोके वर्णितम्। सुसिद्धः सतुबोद्धव्यः सदाशिवसमः प्रिय इत्यपि वाक्यं तत्रैव दृश्यते। एवं सिद्धीनामपि वर्णनं तत्र कृतं। सिद्धीनाम् उत्तम अधम मध्यम सिद्धयः इत्यपि तत्र कथितं। सिद्धीनां विघ्नत्वमपि तत्र प्रतिपादितम्। एवं किञ्चित् भिन्नमेव स्वरूपं योगस्य तत्रापि दृश्यते। परन्तु आधुनिककाले वयं पश्यामः, यत्र वस्तुतः आधुनिककालः कदा प्रभृति अस्तु 19शतकतः इति वयं पश्यामश्चेत्, तदा वयं पश्यामः 19तमे शतके यदा विवेकानन्दस्वामिनः अमेरिका शिकागो गताः, तदारभ्य कदाचित् योगस्य तत्र प्रवेशो जात इति बहूनां मतम्। यतः तत्पूर्वं बहुधा विदेशप्रवासः बहुभिः न स्वीकृतः। बहवः अत्र आसन् योगिनः, परन्तु विदेशप्रवासो नासीत्। परन्तु अत्यन्तं प्रसिद्धाः योगाचार्यास्तावत् परमहंस योगानन्दाः क्रियायोगस्य लाहिरी महाशयानां परम्परायां बाबाजी परम्परा आसीत्। तदनन्तरकाले एव, अर्थात् 1893 मिते काले यदा विवेकानन्दाः तत्र आसन् 1896 इति, तदनन्तरकाले परमहंस योगानन्दा गताः। अनन्तरं ते तत्र सेल्फ रियलाइजेशन फेलोशिप इति लॉस एंजलिस मध्ये ते व्यवस्थापितवन्तः। पुनः जिड्डु कृष्णमूर्ति महोदयाः अपि आसन् अमेरिका देशे। जिड्डु कृष्णमूर्ति महोदयाः यदा तदनन्तरं 10 वर्षानन्तरं गताः, परन्तु आजीवनं तत्रैव पाश्चात्य देशेषु आसन्। तेषां मदनपल्ली तत्र विद्यालयोऽपि वर्तते, परन्तु ते ज्ञानयोगं विकसितवन्तः। तदनन्तरकाले महर्षि महेश योगिनः, ते उत्तरप्रदेशतः ब्रह्मानन्द सरस्वतीनां शिष्याः, ते नेदरलैंड्स गत्वा व्लोड्रॉप प्रदेशे मेरु इति तत्र स्वकीयं वैदिक विश्वविद्यालयं संस्थाप्य बहून् भारतीयान् तत्र नीत्वा योग आयुर्वेद ज्योतिषादि शास्त्राणि बोधितवन्तः। तत्रैव बहवः सम्यक् सुशिक्षिताः अभवन् योग प्रक्रियायां। तदा आयुर्वेदेपि तत्र अयमपि जनः एकदा
नीतः आसीत्। अहमपि तत्र मासत्रयं तैः महर्षि महेश योगिभिः सह आसम्। तदा ध्यानप्रक्रियामपि अधिगतवान् आसम् अहम्। तदा महेश योगिनां भावातीत ध्यानम् इति एतत् अत्यन्तं प्रसिद्धं। सम्प्रति तेन सन्ति, परन्तु सा संस्था कार्यरता वर्तते। तत्र नाडर् इति ते इदानीम् अत्यन्तं श्रद्धया संस्था कार्यं निर्वहन्ति। पुनश्च कालान्तरे श्रील प्रभुपाद महोदयाः अमेरिका गताः। ते भक्तियोगं विकसितवन्तः इस्कान् द्वारा। वयं सर्वे जानीमः इस्कान् प्रभावः कीदृशो वर्तते इति। अतः इस्कान् इति प्रायशः भक्तियोगस्य, तथा भक्तियोगस्यापि प्रभावः सर्वत्र दृश्यते। स्वामी शिवानन्दः इति आदौ मलेशिया तत्र वैद्यवृत्तौ आसीत्, परन्तु अयं महोदयः योगिपुङ्गवः यूरोप् अमेरिका इति सर्वत्र योगकेन्द्राणि आरब्धवान्। पुनः योगविषयकान् 200 ग्रन्थान् रचितवान् इति स्वामी शिवानन्द। अत्र हिमालयेषु अपि महोदयस्य आश्रमः विद्यते। पुनः भगवान् रजनीश इति ओशो, वयं जानीमः तत्र 1970-80s मध्ये रजनीश तस्य महान् प्रभावः आसीत्। सर्वत्र कोटिशः जनाः तद् अनुयायिनः आसन्। तदा डैनमिक् योगा इति स्वीकृत्य भवन्तः पतञ्जलेः पैसिव् योगा तत्र तस्य अधिकप्रभावो नास्ति। योगः नाम डैनमिक् भवतु, डान्स् कुर्वन्तु इत्यादि तद् कथितं। तद् डैनमिक् मेडिटेशन् मध्ये गच्छति। पुनः वयं जानीमः आधुनिक पतञ्जलि नाम्ना बहुधा प्रसिद्धाः BKS अय्यङ्गार् महोदयाः अत्र दृश्यन्ते। तेषां गुरवश्च, ते गुरवस्तावत् श्री कृष्णमाचार्य, द ग्रेट् श्री कृष्णमाचार्य। ते महान्तः योगिनः स्वयं। तयेव बोधितवन्तः देशिकर् महोदयान् प्रति। तदनन्तरं ततः BKS अय्यङ्गार् महोदयाः हठयोगं प्राप्तवन्तः। अनन्तरं स्वकीय कौशलेन तद् सम्यक् विकास्य ते स्वकीय अय्यङ्गार् योगा नाम्नैव ते प्रकाशितवन्तः, प्रचारितवन्तः। तन्मध्ये अरविन्द महोदयानां नाम अवश्यमेव स्वीकरणीयं, यतः इंटेग्रल योगा इति अरविन्द महोदयैः कश्चन योगविशेषः आरब्धः, विकसितः, अधुनापि अत्यन्तं प्रसिद्धो वर्तते। अरविन्दानां बहवः योगग्रन्थाः सन्ति इंटेग्रल योगा विषये। तथा सावित्री इति महाकाव्यमेव एक योगग्रन्थः, यतः तत्र आदितः बहुविध योगविषयाः, यथा योगविघ्नाः, योगानुभवाः, योगे विकासः, अलब्धभूमिकत्वम्, अनवस्थितत्वम् इत्यादि सर्वं सावित्रीकाव्ये दृश्यते इति आश्चर्यं। तथा ते आसन्। पुनः इतोपि अपरे आचार्याः तत्र बिहार स्कूल ऑफ योगा मुंगेर, हिमालयन इंस्टीट्यूट ऑफ योगिक साइंस एंड फिलॉसफी, ईशा फाउंडेशन, मोरारजी देसाई नेशनल इंस्टीट्यूट ऑफ योगा, पतंजलि योगपीठ, शिवानंद योग टीचर कोर्स, योग वेदांत फॉरेस्ट अकाडेमी, कैवल्य धाम इति ते अत्र सन्ति, कुवलयानन्दाः इति एते। पुनः सुदर्शन योग रूपेण श्री श्री रविशंकर महोदयाः, जग्गी वासुदेव महोदयाः, साम्प्रतिकाः इमे योगिनः प्राचीन परंपराम् अनुसृत्य नवीन पद्धतिं योजयित्वा स्वकीयं किमपि तत्र विलक्षणं दर्शयित्वा ते स्वनाम्ना योगाभ्यासं पाठयन्ति, बोधयन्ति, प्रचारयन्ति च। तथा आधुनिकाः सन्ति। अत्र महिलासु एवं वयं पश्यामः, अनी बेसेंट महोदया, तथा अण्णम्माळ् इति एका तमिळ उपशतवर्षीया सा, तथापि हलासनम् इत्यादिकं सुष्ठुतया कर्तुं शक्नोति। अस्माकं महाराष्ट्रेषु वर्तमाना एषा माता अनसूयाबाई इति, एषा योगिनी सिद्ध महिला आसीत्। तथा सहज योगे माता निर्मला नंद इति वर्तते। तथा जम्मलमडक इति तत्र माता इति नाम्नैव प्रसिद्धा, अम्मवारु इति वदामः तेलुगु भाषायां, सापि अस्ति। एवं बहवः स्त्रियः पुरुषाश्च योगम् बहुः कालात् प्रचलितमेव पुनश्च नवीन रीत्या विकसितवन्तः, तथा सर्वदापि योगस्य प्रतिष्ठां कृतवन्तः। आधुनिककाले अस्माकं योग संशोधनमिति वयं पश्यामश्चेत् तत्र
ग्रंथ समीक्षणं, नवीन पाण्डुलिपि ग्रंथानां प्रकाशनम्, अध्ययनं, प्राचीनस्यैव योगस्य आधुनिक उपयुक्तता, यथा आधुनिक मानसशास्त्रं, योगशास्त्रं। यतः योगवासिष्ठ ग्रंथे यथा मानसिक शास्त्रम् आगतं तत् क्वचिदेव अन्यत्र उपलभ्यते। अतः अस्माभिः योगवासिष्ठं, धम्मपदं तथा योगी याज्ञवल्क्यम् इतोपि व्याख्यानानि स्वीकृत्य अस्माभिः नवीनविषयाः चेतव्याः, तथा संशोधनं कर्तव्यम्। तत्रापि मैनुस्क्रिप्ट दृष्ट्या एकं संशोधनं, टॉपिक दृष्ट्या सब्जेक्ट वाइज एकं संशोधनं, पुनः कंपैरेटिव इति एकं संशोधनं। यतः कार्ल युंग इति सिग्मंड फ्रॉइड शिष्यः कश्चन मानसशास्त्रज्ञः आसीत्। सः अस्माकं पतञ्जलि महर्षेः योगशास्त्रम् अधीत्य पाश्चात्य योग विषयान् प्रतिपादितवान्। अतः कंपैरेटिव स्टडी, तुलनात्मकम् अध्ययनमपि कर्तुं शक्यते। तत्र बहवः योगग्रन्थाः हस्तलिखितरूपेणैव इदानीमपि सन्ति। ते ग्रन्थाः चेतव्याः। आश्चर्यं नाम ते बेर्लिन् लैब्ररी, मम एकेन छात्रेण तादृशः कश्चन ग्रन्थः अन्विष्टः। लाहोर मैनुस्क्रिप्ट लाइब्रेरी मध्ये, नेपाल मैनुस्क्रिप्ट लाइब्रेरी मध्ये, बेर्लिन् मध्ये, एवं बहुत्र अन्यत्र, अर्थात भारतदेशात् बहिरेव ग्रन्थालयेषु ते हस्तलिखितरूपेण ग्रन्थाः उपलभ्यन्ते इति अस्माकं विषादकरं, परन्तु सुरक्षिताः सन्ति ते ग्रन्थाः इति आनन्दकरम्। अतः अस्माकं छात्राः एतदर्थं प्रचोदनीयाः यत् भवन्तः सम्यक् अन्विषन्तु, भवन्तः तादृश ग्रन्थान् प्राप्य तत्रस्थान् विषयान् प्रकाशयन्तु इति ते चोदनीयाः। यदि हस्तलिखित ग्रन्थ प्रकाशने रुचिः न स्यात् तथा चिन्ता नास्ति। एकस्य ग्रन्थस्य सम्यक् अध्ययनं कृत्वा विमर्शनात्मकं वा तुलनात्मकं वा विधाय ते ग्रन्थं प्रकाशयितुं शक्नुवन्ति, तथा ते प्रचोदनीयाः। यतः यस्व्यास्, लोनावला कैवल्यधाम, मुंगेर एतादृश संस्थासु आधुनिक पद्धत्या योग प्रक्रियाणां शारीरिक मानसिक परिणामानाम् अध्ययनं क्रियते। तत्र अस्माभिः मनः धातव्यं। यतः साइकोसोमैटिक डिसऑर्डर्स इति वदामः, फिजियोलॉजिकल प्रॉब्लम्स अथवा न्यूरोलॉजिकल प्रॉब्लम्स, यतः सर्वमपि अन्ततो गत्वा मनसा निबद्धम्। अतः तादृशम् अध्ययनं क्रियते चेत् इतोपि अस्माकं माइक्रो रिसर्च इति कर्तुं शक्यते। अन्यथा तावत् वयं केवलं उपरितल संशोधनेन तृप्यामः तर्हि अवश्यमेव अस्माकं संशोधनस्य गरिमा नश्येत्। अतः सर्वथापि अस्माभिः किञ्चित् गभीरमतिभिः भाव्यम् इति अहं पश्यामि। तत्र एतावद् मम सविधे आसीत्, एतावदेव शेर् कृतवान्। इतोपि कियान् समयो वर्तते महोदय? समयदृष्ट्या तु इदानीं 5 निमेषपर्यन्तम् इदानीम् अधिकं वक्तुं शक्यते। तर्हि एतावता कालेन अस्माभिः वैदिककालात् अथवा प्राक् कालादपि योगपरम्परा कथम् अस्मान् प्रति आगता, तत्र विभिन्न कालखण्डेषु ते योगिनः कथं वा योगं समालम्ब्य नवीनं किञ्चित् स्वजीवने आविष्कृतवन्तः, तथा यथा नाथसम्प्रदाये गोरखनाथ महोदयाः, तथा योगवासिष्ठग्रन्थे हठप्रदीपिकासु, हठप्रदीपिकायां, हठतत्त्वकौमुद्यां, हठतारावल्य एवं विभिन्न ग्रन्थद्वारा ते स्वानुभूत योग विषयान् कथं वा आविर्कुर्वन् इति द्रष्टुं शक्यते। अतः एषा योगपरम्परा, परन्तु 19शतकतः किञ्चित् तत्र वैज्ञानिकता आगता। यतः एते सैन्स् एंड टेक्नोलॉजी किञ्चित् ज्ञातवन्तः, अतः तेन सह तुलनां कृत्वा योगविषयाणां विभिन्नं स्वरूपं दर्शितवन्तः। तत्र तावत् विशिष्य कुवलयानन्दस्वामिनः, कुत्र, लोणावला, ते कैवल्यधाम इति तत्र संस्थाप्य तत्र सर्वप्रथमं साइंटिफिक एक्सपेरिमेंट एंड साइंटिफिक एक्सपेरिमेंट इति ते दर्शितवन्तः। तदनन्तरं मुरार्जी देशाई इत्यादयः तत्र गताः। तर्हि साइंटिफिक एक्सपेरिमेंट नाम
अस्माकं पूर्वग्रन्थेषु ये केचन योगविषयाः केवलं दर्शिताः ते वैज्ञानिकयन्त्रसाहाय्येन कथं वा सम्पोषयितुं शक्याः इति ते दर्शितवन्तः। यथा केवलं वयं स्पॉन्डिलैटिस् इति वदामः, परन्तु स्पॉन्डिलैटिस् कारणं, स्पॉन्डिलैटिस् लक्षणं, स्पॉन्डिलैटिस् निवारणम् इति क्रमेण कथं वा ज्ञातुं शक्यते। तथा लिम्बर अर्थात् अस्माकं स्पाइनल कार्ड अधः भागः, मध्यभागः थोरासिक इति। तर्हि एतस्यैव मेरुदण्डस्य अस्माकं पोस्चरल डिफॉर्मिटीस् इति, अर्थात् वयं सम्यक् न उपविशामः तर्हि अस्माकं पोस्चरल डिफॉर्मिटीस् भवन्ति चेत् अस्माकं रोगाः भवन्ति। अतः तन्निवारणार्थं कथं वा साइंटिफिक योगा अस्माभिः आश्रयितुं शक्यः इति तैः दर्शितं। तथा मुंगेर् अपि सम्यक् करोति। इदानीं एस् मध्येपि साइंटिफिक योगा सम्यक् अध्ययनविषयः। एवं आधुनिक भारते इदानीं तावत् ग्रामे ग्रामे पतञ्जलि योग संप्रदायः भिन्न नाम्ना उपलभ्यते। तत्र रामदेव बाबा तेषामपि सर्वत्र शिष्याः सन्ति, प्रचारः अस्ति। अतः येन केनापि प्रकारेण योग परंपरा न लुप्ता। पूर्वं मध्यकाले क्वचित् सरस्वती नदीव अवलुप्ता, परन्तु इदानीं सः विकासकालः आगतः। यतः बहवः जागरूकाः सन्ति, अतः सा योग परंपरा इतोपि वृद्धिं यास्यति इति मम पूर्ण प्रगाढ विश्वासः। तत्र वयमेव प्रमाणं। यदि वयं प्रामाणिकं योगाध्ययनं कुर्मः, अपरान् तत्र प्रचोदयामः, तर्हि अवश्यमेव एषा योगपरम्परा शिखराग्रं यास्यति इति तं कालमपि वयम् अवश्यं द्रक्ष्यामः।